सर्वेषां छात्राणां कृते नमो नमः सुप्रभातम्। हये वयं सन्निविषये पठितवन्तः। अद्य वयं स्वरवर्ण व्यञ्जनवर्ण इति विस्तारेण रूपेण अवगन्तुं शक्नुमः। स्वरवर्ण स्वरवर्णस्य त्रय भागा भवन्ति। प्रथम ग्रीष्मस्वर, द्वितीय दीर्घस्वर, तृतीय मिश्रित स्वर, त्रयोदश स्वरा भवन्ति। तेषु ये स्वरेषु त्रय विभागः भवति, यथा ऋषस्वरः ए ई उ रि लि इति भवन्ति। दीर्घस्वरः आ ई उ इति भवन्ति। मिश्रित स्वरा ए ऐ ओ औ इति भवन्ति। इत्थम् एकं द्वे त्रि चत्वारि पञ्च षट् सप्त अष्ट नव दस एकादश द्वादश त्रयोदश त्रयोदशः स्वरः। वर्णाः, व्यञ्जनवर्णाः, व्यञ्जनवर्णाः त्रयत्रिंशत् भवति। एतेषु अपि हये वयं पठितवन्तः। तेषे केचन भेदा भवन्ति तथा तानि वेदानि अहम् अत्र लिखामि। यथा पा खा गा घा अण इति कारणं भवति इति वयं सर्वे अवगन्तुं शक्नुमः। च छ ज झ ञ इति च वर्गः भवति। ता था दा दा धा इति पैरवर्गः भवति। ता था दा धा न इति पैरवर्गः भवति। पा था इति पयवर्ग भवति। एतेषु व्यञ्जनवर्णेषु किञ्चित् भेदाः भवन्ति। यथा प्रथम द्वितीय व्यञ्जनवर्ण खर्वर्ण भवति इति इति व्यञ्जनवर्ण खर वर्णा भवति। खर वर्गस्य तृतीय वर्णा ग ज म द ब इति वर्णा जश् भवति।
इति वर्णा जश भवति। ये वर्ग से पंच वर्ण ण य ण न म इति व्यंजन वर्ण अनुनासिक भवति। अनुनासिक प्रथम द्वितीय तृतीय चतुर्थ वर्ग से वर्ण मिलित्वा जल वर्ण भवन्ति। इति वर्ण प्रथम द्वितीय तृतीय चतुर्थ इति वर्ण जल वर्ण भवन्ति। इतम इति ये व्यंजन वर्ण संधि प्रकरणे आवश्यकं भवति। अतः अर्थः इति विषये अभवन्तु ज्ञातवन्तः। तत्पश्चात् सा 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 इति विषये जनाः कथयन्ति यत् एषः वर्णः शङ्करवालस्य है। ऐसा वर्ण षटकोण वाला से है। ऐसा वर्ण वर्ण स्लेट वाला से इति उचितवन्तः। परंतु व्याकरणे अस्य विषये अस्य नामकरणं कथं भवति इति वर्ण व्यंजनवर्णे विषये कथयन्ति इचु यशानां तालु इचु यशानां तालु। अर्थात एषा व्यंजन वर्ण तालव्य शय वर्तते। तालव्य शय न कि शंकर वाला शय की प्रतिनिधि न। रेषु रसानां मूर्धा रेषु रसानां मूर्धा श व्यंजन वर्ण मूर्धन्य भवति। मूर्धन्य श अस्य कृते सूत्र वर्तते ऋतुलसानां दन्ता अर्थात व्यंजन वर्ण दंतव्य वर्तते। दंतव्य अतः वयम सदैव तालव्यश मूर्धन्यश दंतव्यश इति एव वक्तुं शक्नुमः। अथ संस्कृते अनुस्वारः इत्थं चित्तं ये भवति तद् तद् कथयति अनुस्वारः। अस्य तात्पर्य मैं नै वा भवति। इति चिन्हं विसर्गः भवति। यदा वयम् इत्थं चिन्हस्य प्रयोगं कुर्मः तदा विसर्गः भवति। तत्पश्चात् वयम् अस्माकं मूलप्रकरणे सन्धिविषये आगच्छामः।